कंठे कंठे संस्कृतं वसतो वसतो रामचरितं प्रियजन भाषा संस्कृतं वसतो वसतो रामचरितं प्रियजन भाषा संस्कृतं साने साने भारत देशे सदने सदने संस्कृतं कालिदासो जने जने कंठे कंठे संस्कृतं कालिदासो जने जने कंठे कंठे संस्कृतं मुनिजनवाञ्छा कविजनवाञ्छा प्रियजनवाञ्छा संस्कृतं मुनिजनवाञ्छा कविजनवाञ्छा प्रियजनवाञ्छा संस्कृतं वदने वदने कार्यक्षेत्रे वार्तालापे संस्कृतं कालिदासो जने जने कंठे कंठे संस्कृतं कालिदासो जने जने कंठे कंठे संस्कृतं ग्रामे ग्रामे नगरे नगरे गेहे गेहे संस्कृतं कालिदासो जने जने कंठे कंठे। नमो नमः। मम नाम गायत्री चन्द्रकान्तः पुत्र। अद्य अहं कालिदासस्य जन्मकालः इति विषये भाषणं करोमि। कालिदासः संस्कृतसाहित्यस्य प्राचीनः कविः अस्ति। संस्कृतस्य पुराकालिकाः कवयः स्वविषये न किमुक्तम्। कालिदासेनापि स्वस्य ग्रन्थेषु स्वविषये किमपि नोक्तं। कालिदासः कदा जन्म लब्धम् इत्यस्मिन् विषये विदुषां मतवैभिन्यम् अस्ति। अत्र विस्तारभूयात् तेषां चर्चा विस्तृतरूपेण न क्रियते, तथा उल्लेखमात्रं क्रियते। विद्वद्भिः कालिदासस्य जन्मसमयः ईस्वीसन् पूर्वः प्रथमशताब्दी यावत् षष्ठीशताब्दीपर्यन्तं मनुते। धन्यवादः। नमो नमः। अहं संजना पवार अस्मि। अद्यतन कार्यक्रमे अहं महाकवि कालिदासस्य महत्त्वं कथयामि। अधुना वयं प्रारम्भं कुर्मः। महाकवि कालिदासः विश्वप्रसिद्धः कविः अस्ति। संस्कृतभाषाया साहित्यकोशे नैके कवयः स्वकाव्यप्रतिभया रत्नानि एव निवसन्ति। महाकवि कालिदासः तेषु मुकुटमणिः इव विराजते। सः पूर्वजीवने कालीमातुः भक्तः आसीत्। तस्याः प्रसादेन सः महाकवि कालिदासः अभूत्। कालिदासेन त्रीणि नाटकानि रचितानि। तस्य अभिज्ञानशाकुन्तलम् एतत् नाटकं विश्वप्रसिद्धं। कालिदासस्य मेघदूतम् एतत् खण्डकाव्यं संस्कृतसाहित्ये विराजते। कालिदासेन रघुवंशं तथा कुमारसम्भवम् एते द्वे महाकाव्ये अरचयत्। मम नाम आर्या। अद्य दिने अहं कालिदासस्य एकां कथां कथयामि। अस्ति उज्जयिन्यां विक्रमः नाम भूपालः। प्रजारक्षणपरः अपि सः नित्यं काव्यशास्त्रविनोदेन कालं नयति। कविषु पण्डितेषु च सत्कारपूर्वकं धनं वितरति। कालिदास नाम महाकविः तस्य सभां राजकविः आसीत्। कश्चित् पण्डितः चिन्तयति, उज्जयिनीं गच्छामि, स्वकवित्वं दर्शयामि, राजकविपदं च विन्दामि इति। अतः सः शीघ्रमेव उज्जयिनीं प्रतिष्ठते। सुधे किं करा? मम विद्यालये कालिदासदिनम् अस्ति। तत्र भाषणं, नाटकं, गीतम् इत्यादि कार्यक्रमाः सन्ति। भवती कालिदासस्य किं करोति? अहं स्वागतगीते अस्मि। मम सखी नाटके सन्ति। केचन बालिकाः केवलं गीते सन्ति। निपुणा खलु पुत्री? सुधे कुत्र असि? अहमत्र अस्मि। किमर्थं? भवती अद्य कलाविद्यालयं गच्छति? किमर्थं भवती अपि आगच्छति वा? युवां मिलित्वा कस्मिन् कार्यक्रमे स्तः वा? आवां मिलित्वा कालिदासाष्टके स्वः। पुत्री किं कुर्वन्ति मिलित्वा? अद्य पुत्र्याः विद्यालये कालिदासोत्सवः अस्ति। शीघ्रं गत्वा पुरतः उपविशामः। कालिदास उत्सवस्य कार्यक्रमः केवलं कार्यक्रमः एव? आम्। सुधे पश्य, न केवलं कार्यक्रमः, अपि तु संस्कृते संस्कृताश्रितः। विना वेदं, विना गीतां, विना रामायणीं कथां, विना कविं कालिदासं कीदृशी भारतीयता। अद्य आषाढमासस्य प्रथमदिनं नाम कालिदासदिनं।
कालिदासः विश्वप्रसिद्ध कविः कालिदासः भारतस्य शेक्स्पियर् इति जनः मन्यन्ते। सः न केवलं भारतस्य अपि तु विश्वस्य सर्वश्रेष्ठः कविः। संस्कृतसाहित्ये महाकवि कालिदासस्य योगदानम् अप्रतिमम्। अद्य महाकवि कालिदासस्य स्मरणदिनं, तदर्थं वयं सर्वे समुपस्थिताः। एवं वा इदानीम् आवां मिलित्वा कालिदास उत्सवस्य प्रयोजनं ज्ञातवत्यः। धन्यवादः। जयतु संस्कृतं, जयतु भारतम्। सर्वेषाम् अवधानम् अत्र भवेत्। इदानीं वयं कालिदासदिनविषये यद्यत् एतैः छात्रैः अत्र दर्शितं तत् वयं सर्वेपि मनसा दृष्टवत्यः। सत्यं खलु? किं किम् आसीत् तत्र? नाटकं, गीतं, स्तोत्रं, पुनश्च कालिदासस्य ग्रन्थानां विषये तेन किं लिखितं, किमर्थं तत् काव्यं लिखितम्, एतस्य विषये छात्रैः सर्वं प्रदर्शितमस्ति। तर्हि संस्कृतमाध्यमेन एव प्रदर्शितं। तर्हि ज्ञातवत्यः वा? कळलं का सगळ्यांना? संस्कृतमधून जवळ कार्यक्रम झाला कळला का तुम्हाला? हां, तर्हि अस्माकं वारं यदि वयं संस्कृत अध्ययनं कुर्मः, संस्कृतश्रवणं कुर्मः, यतोहि कालिदासो जने जने कण्ठे कण्ठे संस्कृतम्। अस्मिन् गीते भवद्भिः अन्तिमा या पङ्क्ति आसीत् तत्र आसीत् वार्तालापे संस्कृतं, न तु केवलं कण्ठस्थीकरणम् अपेक्षितं। म्हणजे फक्त कंठस्थीकरण करणे, पाठांतर करणे एवढं अपेक्षित नाहीये, तर वार्तालापः नाम संभाषणं। संस्कृतमाध्यमेन सम्भाषणं यदि वयं सातत्येन कुर्मः, अष्टमी कक्षातः चेत् दशमी कक्षापर्यन्तं सम्यक् योग्यरीत्या स्वमनसा वक्तुं शक्नुमः। तर्हि अद्यपर्यन्तं ये कार्यक्रमाः अत्र सञ्जाताः ते अत्यन्तम् उत्तमाः आसन्। तेषां मार्गदर्शिका उत्तमं मार्गदर्शनमपि कृतवती। अतः सर्वेषाम् अभिनन्दनानि कृत्वा अहं किञ्चित् कालिदासविषये वक्तुं प्रयत्नं करोमि। वस्तुतः कालिदासमहोदयः विषये वक्तव्यं नाम तत्र एकमासः न एकवर्षमपि न्यूनं। यतोहि एकस्य काव्यस्य निमित्तम् एकमासपर्यन्तं कदाचित् अधिकं वयं तत्र विवरणं कर्तुं शक्नुमः। तादृशं तत्र सामर्थ्यं वर्तते। हिमालयं समारभ्य यावत् हिन्दु सरोवरं तं देवनिर्मितं देशं हिन्दुस्थानं प्रचक्षते। अस्माकं भारतीयत्वं बहुवारं द्विवारं त्रिवारं एकं श्लोकं सर्वाः श्रुतवत्यः। विना वेदं विना गीतां विना रामायणं कथा विना कविं कालिदासं कीदृशी भारतीयता। अस्माकं भारतीयानां मानदण्डः के सन्ति? तर्हि अस्माकं ये ग्रन्थाः सन्ति, ग्रन्थानाम् अध्ययनम् अत्यन्तं महत्त्वपूर्णं वर्तते। तर्हि कालिदासस्य के ग्रन्थाः, तस्य विषये अधिकं विवरणम् अहं न करोमि। तेषां जीवनविषये अपि एका बालिका अत्र सविस्तरम् उक्तवती। तेषां यः जन्मकालः अस्ति सः तत्र लिखितः नास्ति, कुत्रापि लिखितः नास्ति। किमर्थं? प्राचीनकवयः स्वप्रसिद्धिपराङ्मुखः आसन्, अतः स्वस्य विषये ते कुत्रापि किमपि अधिकं न लिखति स्म। तेन वयं सम्यक्तया वक्तुं न शक्नुमः कालिदासस्य कालः कदा। परम् अन्यैः कविभिः तेषां यद् वर्णनं कृतमस्ति, तस्य स्तुतिः कृता वर्तते, तेन वयं ज्ञातुं शक्नुमः सामान्यतः तृतीयशतकस्य अन्तिमः कालः, चतुर्थशतकस्य प्रथमः कालः मध्ये कदाचित् कालिदासः सञ्जातः इति। नमो नमः। अहं वैष्णवी। अहं ध्येयमन्त्रं गायामि। पठामि संस्कृतं नित्यं, वदामि संस्कृतं सदा, ध्यायामि संस्कृतं सम्यक्, वन्दे संस्कृतमातरं। संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहं। संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरं। संस्कृतस्य कृते जीवन्, संस्कृतस्य कृते यजन्, आत्मानमाहुतं मन्ये, वन्दे संस्कृतमातरं। पठामि संस्कृतं नित्यं, वदामि संस्कृतं सदा, ध्यायामि संस्कृतं सम्यक्, वन्दे
मातरम् वन्दे